नमस्सर्वेभ्यः। अद्य परमलघु मंजूषायां 12 पाठः, एप्रिल् मासस्य 3 दिनाङ्कः। अद्य वयं स्फोटनिरूपणं पठामः। आदौ मङ्गलम्। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। शिवन्नत्वा हि नागेशे नानिन्द्या परमा लघुः वैयाकरणसिद्धान्तमञ्जूषैषा विरच्यते। गतवर्गे व्यञ्जनाप्रकरणम् अधीतम्। वृत्तिः त्रेधा भवति। शक्तिः लक्षणा व्यञ्जना चेति। तत्र व्यञ्जनावृत्तेः विषये अधीतवन्तः। वक्त्रादिवैशिष्ट्यज्ञान प्रतिभाद्युद्बुद्धः संस्कारविशेषः व्यञ्जना इति व्यञ्जनायाः स्वरूपम्। व्यञ्जना कश्चित् संस्कारः। सः संस्कारः कथम् उद्बुद्धः भवति? वक्त्रादिवैशिष्ट्यज्ञानेन। वक्ता श्रोता प्रकरणम् अन्यस्य सन्निधिः इत्यादीनां ज्ञानेन सह कृतः प्रतिभया उद्बुद्धः संस्कारविशेषः व्यञ्जना इत्युच्यते। अस्याः वृत्तेः मुख्यार्थबाधनिरपेक्षबोधजनकत्वम् अस्ति। अर्थात् प्रयुक्तानां पदानां यः वाच्यः अर्थः सः युज्यते एव, तत्र न काप्यनुपपत्तिः। गतोस्तमर्कः इत्युक्ते सूर्यः अस्तङ्गतः इति शक्यार्थः, तस्य बाधः नास्ति। तेन सह अन्ये केचन विशिष्टाः अर्थाः बुध्यन्ते, तेषां बोधः व्यञ्जनावृत्त्या भवति इति सिद्धान्तः। मुख्यार्थसम्बन्ध असम्बन्धसाधारणम्। लक्षणावृत्त्यां लक्ष्यार्थः सर्वदा शक्यार्थेन सम्बद्धः एव भवति, किन्तु व्यञ्जनावृत्त्याम् असम्बद्धस्याप्यर्थस्य भानं भवति। प्रसिद्ध अप्रसिद्धार्थविषयकम्। व्यञ्जनाया बोध्यमानः अर्थः क्वचित् प्रसिद्धः क्वचित् च अप्रसिद्धः। इयञ्च व्यञ्जना न केवलं पदनिष्ठा अथवा वाक्यनिष्ठा, अपि तु शब्दे अर्थे पदे पदैकदेशे वर्णरचनायां चेष्टादिषु सर्वत्र भवति। अतः अवाच्या अपि व्यञ्जना भवति, अर्थात् वाच्यं विना अपि व्यङ्ग्यार्थस्य प्रतीतिः कदाचित् भवति। वक्त्रादिवैशिष्ट्यज्ञानं व्यङ्ग्यविशेषबोधे सहकारी। वक्तुः ज्ञाने सति कश्चन विशेषार्थः कदाचित् स्फुरति, किन्तु सर्वत्र एतदपेक्षितमिति नास्ति। कदाचित् तु वक्तृज्ञानं विनापि श्रोतृज्ञानं विनापि व्यङ्ग्यार्थस्य भानं भवति। ज्ञाने सति विशिष्टस्य अर्थस्य भानं भवितुम् अर्हति केषुचित् प्रसङ्गेषु, प्रकरणम् आश्रित्य निर्धारणीयः। तार्किकमते व्यञ्जना लक्षणया गतार्था इति वदन्ति। अर्थात् यत्र यत्र व्यङ्ग्यार्थस्य भानं भवति तत्र सर्वत्र लक्षणया एव निर्वाहः कर्तुं शक्यते। अतः पृथक् वृत्तेः कल्पना नावश्यकी इति तेषां मतं। किन्तु वैयाकरणमते व्यञ्जनायाः स्वीकारः अनिवार्यः। यतोहि अस्माकं परमसिद्धान्तः स्फोटः सोऽपि व्यङ्ग्ये एव, न तु साक्षाद्वाच्यः। निपातादिषु अपि अस्माभिः द्योतकत्वम् अङ्गीक्रियते, यच्च स्वसमभिव्याहृत पदनिष्ठ शक्ति व्यञ्जकत्वम् इति वर्ण्यते। किञ्च लक्षणया व्यञ्जनायाः गतार्थत्वं न सम्भवति उक्तकारणैः। मुख्यार्थबाधः नास्ति, मुख्यार्थेन सम्बन्धः अपि नापेक्ष्यते इत्यतः लक्षणया व्यञ्जनायाः गतार्थत्वम् अङ्गीकर्तुं न शक्यते। पृथक् वृत्तित्वेन व्यञ्जना अङ्गीकार्या एव इति वैयाकरणसिद्धान्तः दृष्टः। ततः अग्रिमं प्रकरणं ग्रन्थे स्फोटनिरूपणम्। ग्रन्थस्य आदौ एव वृत्तेः प्राक् स्फोटस्य अष्टविधतां प्रतिपाद्य तस्य शब्दस्य प्रामाण्यमस्ति, अर्थात् ज्ञाने करणत्वमस्ति। शाब्दबोधः कथं भवति इति निर्वर्ण्य वृत्तिग्रहः, वृत्तिज्ञानं वृत्तिविशिष्टज्ञानं शाब्दबोधे हेतुः। तर्हि का नाम वृत्तिः इति चेत् शक्तिः लक्षणा व्यञ्जना इत्येवं तिस्रः वृत्तयः भवन्ति इति प्रतिज्ञाय तासां वृत्तीनां स्वरूपमपि निर्वर्ण्य
अधुना स्फोटो नाम कः? स्फोटः नाम शब्दः इत्युच्यते। वृत्त्याश्रयः शब्दः। शब्दस्य किं स्वरूपम् इति विचारयितुं प्रवर्तते। यतोहि अस्मन्मते शब्दः एव ब्रह्मस्वरूपम्। यत् वेदान्तिभिः परब्रह्म इति उच्यते तत्सदृशः एव शब्दब्रह्म अस्माभिः अङ्गीक्रियते। तत्कारणत्वेन च शब्दस्य नित्यत्वम् अपि अभ्युपगम्यते, यच्च अन्यैः दार्शनिकैः नाङ्गीक्रियते। तार्किकैः शब्दस्य अनित्यता एव प्रतिपाद्यते, न तु नित्यता। अत एव शब्दस्य स्वरूपं किम् इति विमृष्टुम् इदं प्रकरणम् आरभते। ननु कोऽयं वृत्त्याश्रयः शब्दः? वृत्तिः यत्र भवति, शक्तिः, लक्षणा, व्यञ्जना वा, तत्र तदाश्रयत्वेन कश्चित् शब्दः भवति। किञ्च तेन बोध्यः कश्चित् अर्थः। यथा शक्तं पदं शक्यः अर्थः, लाक्षणिकं पदं लक्ष्यः अर्थः, व्यञ्जकं पदं व्यङ्ग्यः अर्थः इत्येवं भवति। अतः वृत्त्याश्रयः शब्दः कः नाम किं स्वरूपः इति प्रश्नः। वर्णाः प्रत्येकम् इति चेत् न। वर्णाः अकार ककारादयः प्रत्येकम् अर्थं बोधयन्ति इति चेत् न। द्वितीयादिवर्णोच्चारणवैयर्थ्यापत्तेः। यदि एकः वर्णः एव अर्थं बोधयति इत्यङ्गीक्रियते तर्हि रामः इति वक्तव्ये रेफमात्रस्य उच्चारणेन अर्थस्य प्रतीतौ आकारमकारादीनाम् उच्चारणं व्यर्थं स्यात्। अतः वर्णः वाचकः इति स्वीकर्तुं न शक्यते। नापि वर्णसङ्घातः। अस्तु तर्हि रेफ आकार मकार अकाराणां समूहः। एवञ्च घटः इति वक्तव्ये घकार अकार टकार अकार विसर्गाणां सङ्घातः नाम समूहः घटपदार्थस्य वाचकः इति वदामः इति चेत् तदपि न शक्यते। उच्चरितप्रध्वंसित्वेन यौगपद्य असम्भवात्। सङ्घातः अथवा समूहः कुत्र भवति? यत्र एकस्मिन् काले एकस्मिन् देशे बहूनां व्यक्तीनां स्थितिः सत्ता भवति, तत्रैव सङ्घातः। अत्र तु यौगपद्यं नास्ति, अर्थात् एकः वर्णः घटः घकारः उच्चार्यते, द्वितीयस्य अकारस्य उच्चारणवेलायां घकारः नष्टः। अकारः उच्चरितः, तृतीयस्य टकारस्य उच्चारणवेलायां घकारोऽपि नष्टः अकारोऽपि नष्टः। तर्हि कुत्र अस्ति सङ्घातः? उच्चरितप्रध्वंसित्वेन यौगपद्य असम्भवात्। अभिव्यक्तेः उत्पत्तेर्वा क्षणस्थायित्वात्। ये शब्द अनित्यत्ववादिनः तेषां मते वर्णानाम् उत्पत्तिः, अर्थात् वर्णाः उत्पद्यन्ते नश्यन्ति, पुनरुत्पद्यन्ते नश्यन्ति इति। अन्येषां मते वर्णाः नित्या इति चेत् अभिव्यज्यन्ते, सर्वदा भवत्येव शब्दः, किन्तु वाचा अभिव्यक्तिः भवति इति। उभयथापि अभिव्यक्तेः उत्पत्तेर्वा क्षणस्थायित्वात्। सो इट्स् वेरी वेरी मोमेण्टरी। सो क्षणात्मककालस्य प्रत्यक्ष अयोग्यत्वेन स च कालः प्रत्यक्षतया अनुभवितुं न शक्यते इति तदवच्छिन्नवर्णस्यापि अप्रत्यक्षत्वात्। अतः पदस्य प्रत्यक्षत्वमेव न भवति, वर्णाः प्रत्येकम् अप्रत्यक्षाः। उच्चारण अधिकरणकालोत्तरकालवृत्ति ध्वंसप्रतियोगित्वम् उच्चरितप्रध्वंसित्वम्। अत्र उक्तम् उच्चरितप्रध्वंसित्वेन यौगपद्य असम्भवात्। कः अर्थः उच्चरितप्रध्वंसित्वस्य इति चेत् उच्चारण अधिकरणकालः। उच्चारणस्य अधिकरणत्वेन कश्चित् कालः विद्यते, तदुत्तरकाले यः ध्वंसः तत्प्रतियोगित्वं नाम यस्मिन् क्षणे उच्चरितं तदग्रिमकक्षणे ध्वंस एव, क्षणमात्रमपि न तिष्ठन्ति वर्णाः इति स्थितिः। अतः उच्चारण अधिकरणकालोत्तरकालवृत्तिध्वंसप्रतियोगित्वम् उच्चरितप्रध्वंसित्वम्। इको एणसि इत्यादौ तस्मिन् इति परिभाषोपस्कृतवाक्यार्थे अयं पूर्वः अयं परः इति नष्टस्य प्रत्यक्षविषय इदं शब्देन पौर्वापर्य व्यवहार अयोगाच्च। इको एणचि इत्यत्र किम् उच्यते? तस्मिन् इति निर्दिष्टे पूर्वस्य इति परिभाषा उपतिष्ठते सप्तम्याः श्रवणेन। तथा च अजव्यवहितपूर्वस्य इकः, अर्थात् अयम् अच् परः अयं च इक् पूर्वः, अस्माद् अचः पूर्वस्य इकः स्थाने यणादेशः इत्यादि उच्यते। तत्र यदि
एवं परामर्शवेलायां पूर्वः इग्वर्णः अपि नास्ति, परः अज्वर्णः अपि नास्ति, तर्हि अयं पूर्वः अयं परः इत्यादि व्यवहारः न युज्यते एव। एवञ्च एतत् स्वीकर्तुं न शक्यते इति शब्दस्यैव वर्णसङ्घातं पदम् इत्युक्ते तादृशस्य पदस्यैव अप्रत्यक्षत्वात्, प्रत्यक्षतया ज्ञातुम् अशक्यत्वात् अस्य अङ्गीकारः कर्तुम् अशक्यः इति नागेशस्य मतम्। यत्तु तार्किकाः, तर्हि तार्किकाः किं वदन्ति अस्य इति चेत् वर्णानाम् अनित्यत्वे अपि उत्तरोत्तरवर्णे पूर्वपूर्ववर्णवत्वम् अव्यवहितोत्तरत्वसम्बन्धेन संस्कारवशात् गृह्यते इति पदस्य प्रत्यक्षत्वात् शाब्दबोधः। यद्वा पूर्वपूर्णवर्णजाः शब्दाः शब्दजशब्दन्यायेन चरमवर्णप्रत्यक्षपर्यन्तं जायमाना एव सन्तीति न परप्रत्यक्ष अनुपपत्तिः। यद्वा पूर्वपूर्णवर्ण अनुभवजन्य संस्कार सध्रीचीन चरमवर्णानुभवतः शाब्दबोधः इत्याहुः। त्रेधा समाधानम् उच्यते तार्किकैः। वर्णसङ्घातः प्रत्यक्षः न भवति, तेन कारणेन शाब्दबोधस्य संभवः नास्ति इति या आपत्तिः प्रदर्शिता, तस्य उत्तरत्वेन त्रेधा समाधानं प्रस्तूयते तार्किकैः। प्रथममस्ति वर्णानाम् अनित्यत्वे अपि। सत्यं वर्णाः नित्याः, अर्थात् उच्चरितप्रध्वंसिनः। उच्चारण अधिकरणः यः कालः तत्समनन्तरं तदुत्तरकाले ध्वंसः एव। तथापि वर्णानाम् अनित्यत्वे अपि उत्तरोत्तरवर्णे पूर्वपूर्णवर्णवत्वम् अव्यवहित उत्तरत्वसम्बन्धेन संस्कारवशात् गृह्यते। उत्तरोत्तरवर्णे अर्थात् घकारः उच्चरितः नष्टः, इदानीम् अकारः उच्चार्यते, घकारः नास्ति, तथापि घकारवत्वम् अकारे अङ्गीक्रियते। केन सम्बन्धेन? अव्यवहित उत्तरत्वसम्बन्धेन, अर्थात् अव्यवहित पूर्वत्वसम्बन्धेन घकारः अकारे विद्यते। यद्यपि घकारः नष्टः, तथापि अव्यवहितोत्तरवर्णे अर्थात् अकारे घकारस्य सत्ता अङ्गीक्रियते संस्कारवशात्। अर्थात् घकारवत्वम् अकारे अङ्गीक्रियते अव्यवहित उत्तरत्वसम्बन्धेन संस्कारकारणेन। घकारस्य उच्चारणे यः संस्कारः उत्पन्नः तद्वशात् अकारः घकारवान्। पुनश्च यः टकारः तृतीयः सः अकारवान्, अकारश्च घकारवान् इत्यतः घकार अकारवान् टकारः। चतुर्थः वर्णः पुनश्च अकारः, घकार अकार टकारवान् सः अकारः। अन्ते तु विसर्गः। तस्मिन् सर्वेषां वर्णानां सत्ता अङ्गीक्रियते। तेन पदस्य प्रत्यक्षत्वात् उत्तरोत्तरवर्णे पूर्वपूर्णवर्णवत्वम्, पूर्वपूर्ववर्णाः उत्तरवर्णे सन्ति इति तेषां सत्ता अव्यवहित उत्तरत्वसम्बन्धेन संस्कारवशात् गृह्यते इति पदस्य प्रत्यक्षत्वात् शब्दबोधः। एवञ्च विसर्गस्य उच्चारणसमये सर्वेषां वर्णानां विसर्गेणैव भानं भवति, तेन च शब्दबोधो भवति। तत्र पदं प्रत्यक्षम् इति एकं मतम्। द्वितीयं वदन्ति यद्वा पूर्वपूर्ववर्णजाः शब्दाः शब्दजशब्दन्यायेन चरमवर्णप्रत्यक्षपर्यन्तं जायमाना एव सन्तीति। न पदप्रत्यक्ष अनुपपत्तिः। अथवा द्वितीयं समाधानमुच्यते शब्दजशब्दन्यायः। एषः तरङ्गेषु उपयुज्यते, वीचीज तरङ्गन्यायः इति. So it is like the transmission of waves. Okay, so even in the modern wave theory, it is not a even when we talk about vibrations and all, so when vibrations spread through the air or when waves spread through the water, it is like one wave generates another wave which generates another wave which generates another wave and so on. अतः सः वीचिज तरङ्गन्यायः इत्युच्यते. So वीचि, even though it is not moving itself, it generates waves further on and therefore the wave appears to be moving.
even though the particles are there. So it is the movement of the wave, which is a transmission or generation of waves. अतः एकस्मात् तरङ्गात् अन्यः तरङ्गः जायते, तस्मात् अन्यः तरङ्गः, तस्मात् अन्यः तरङ्गः इति तत्समानाकृत्य शब्दज-शब्दन्यायेन पूर्वपूर्ववर्णजाः शब्दाः, अर्थात् एकः घकारः अन्यं घकारं जनयति, पुनश्च अन्यं घकारं जनयति इत्येवं पूर्वपूर्ववर्णजाः शब्दाः शब्दज-शब्दन्यायेन चरमवर्णप्रत्यक्षपर्यन्तं, यावत् पर्यन्तम् अन्तिमः वर्णः उच्चार्यते तावत् पर्यन्तं पूर्वपूर्ववर्णैः पुनः पुनः तेषां उत्पत्तिः भवति इत्यतः जायमाना एव सन्ति इति न परप्रत्यक्ष अनुपपत्तिः। अर्थात् चरमवर्णप्रत्यक्ष वेलायां यद्यपि उच्चरितः प्रथमः घकारः नष्टः तथापि तज्जन्यजन्यजन्यजन्यजन्यः कश्चित् घकारः भवति इत्यतः पदं प्रत्यक्षं भवति। यद्वा पूर्वपूर्ववर्णजाः शब्दाः शब्दज-शब्दन्यायेन चरमवर्णप्रत्यक्षपर्यन्तं जायमाना एव सन्ति इति न परप्रत्यक्ष अनुपपत्तिः इति द्वितीयं समाधानम् उच्यते तार्किकैः। So yes, so the comment is, then in that case we are not hearing the original sound but its duplicate, isn't it? Since the charama varna may or may not be very close to the original. Yes, तथा तत्र अत्र उच्यमानेषु सर्वेषु समाधानेषु आपत्तिः अस्त्येव. It doesn't, it's not very convincing, but I mean they are trying different things. Yes. Yadva अथवा, so one more they say, पूर्वपूर्ववर्ण अनुभवजन्य संस्कार सध्रीचीन चरमवर्ण अनुभवतः शाब्दबोधः इत्याहुः. सो पूर्वपूर्ववर्ण अनुभवः, यदा घकारः उच्चार्यते घकारस्य श्रवणं भवति तदा कश्चित् संस्कारः भवति, अनुभवः संस्काररूपेण भवति। पुनः अकारस्य कश्चित् संस्कारः, टकारस्य कश्चित् संस्कारः, पुनः तदुत्तर अकारस्य कश्चित् संस्कारः, एतैः संस्कारैः सहितस्य चरमवर्ण अनुभवतः अन्ते यदा अन्तिमः वर्णः श्रूयते तदा तत्र पूर्वेषां सर्वेषामपि वर्णानां संस्कारः भवति। चरमः वर्णः अनुभूयते तस्मिन् क्षणे पूर्वेषां सर्वेषामपि वर्णानां संस्कारः अस्ति, ततः शाब्दबोधः। एवं पूर्वपूर्ववर्ण अनुभवजन्य संस्कार सध्रीचीन, सध्रीचीन नाम सहित इत्यर्थः, तेन सहितस्य चरमवर्णस्य अनुभवतः शाब्दबोधः इत्याहुः तार्किकाः आहुः। एवं वदन्ति। किं प्रथमतः उक्तवन्तः उत्तरोत्तरवर्णे पूर्वपूर्ववर्णवत्वम् अव्यवहित उत्तरत्व संबंधेन गृह्यते इति एकं समाधानम्। अथवा शब्दज-शब्दन्यायेन चरमवर्ण उत्पत्ति पर्यन्तं पूर्वपूर्ववर्णाः जायमाना एव भवन्ति, अन्तिमक्षणे सर्वेषां प्रत्यक्षत्वं भवति इति द्वितीयम्। अथवा पूर्वपूर्ववर्णानां यः अनुभवः तेन सहितस्य अन्तिमवर्णस्य तज्जन्यः यः संस्कारः तत्सहितस्य चरमवर्णस्य अनुभवेन शाब्दबोधः भवति इति त्रेधा समादधति तार्किकाः। तन्न एतत् किमपि न युक्तम् इति निराक्रियते नागेशेन। किमर्थम् इति चेत् आद्ये okay, अत्र प्रश्नः, how is the third one different from the first one? प्रथमतः प्रथम समाधाने वर्णस्यैव सत्ता उच्यते, अर्थात् पूर्ववर्णः एव द्वितीयवर्णे अस्ति, घकारः अकारे विद्यते अव्यवहितोत्तरत्व संबंधेन, पुनश्च घकार अकारौ टकारे विद्येते इत्येवम्। अत्र तु वर्णस्य सत्ता न नोच्यते, अपि तु वर्णेन वर्णस्य अनुभवेन जन्यः संस्कारः, बुद्धौ यः संस्कारः तस्यैव सत्ता प्रतिपाद्यते। आद्ये अयं पूर्वः अयं परः इति
अभिलाप असंभवेन अव्यवहित उत्तरत्व संबंध अयोगात्। आद्ये समाधाने उत्तरोत्तरवर्णे पूर्वपूर्ववर्णवत्वं नाम घकारवत्वम् अकारे, अकारवत्वं घकार अकारवत्वं टकारे इत्येवम् उच्यते। तच्च कथम् उच्यते? अव्यवहित उत्तरत्व संबंधेन। कथं केन संबंधेन? वस्तुतः सः वर्णः नास्ति, उच्चरितः विनष्टः, तर्हि कथम् उच्यते? संबंधः कश्चित् कल्प्यते, अव्यवहित उत्तरत्व संबंधः इति। किन्तु तस्य संबंधस्य अयोगात्। आद्ये अयं पूर्वः अयं परः इति अभिलाप असंभवेन अव्यवहित उत्तरत्व संबंध अयोगात्। यदा द्वयोः युगपत् सत्ता भवति तत्र अयं पूर्वः अयं परः इति निर्देष्टुं शक्यते। So when there are two things which are present at the same time, then you can decide ayam purvaha ayam paraha iti. Atra tu na bhavatyeva. So the first letter is there. By the time the second letter comes, the first letter is already gone. Saha purvaha iti katham uchyate. आद्ये अयं पूर्वः अयं परः इति अभिलाप असंभवेन अव्यवहित उत्तरत्व संबंध अयोगात्। नष्ट विद्यमानयोः अव्यवहित उत्तरत्व संबंधस्य वक्तुम् अशक्यत्वाच्च। किञ्च अव्यवहित उत्तरत्वं कुत्र भवति? द्वयोः सत्तायां भवति। नष्ट विद्यमानयोः, एकः नष्टः अपरः विद्यमानः, तत्र अव्यवहित उत्तरत्व रूपः संबंधः कथं? संबंधः एव कथं? कश्चित् नष्टः कश्चित् विद्यते, विद्यमानयोरेव द्वयोः संबंधः कल्पयितुं शक्यः। एकः नष्टः अपरः विद्यमानः इति चेत् संबंधः वक्तुम् अशक्यः। नष्टविद्यमानयोः अव्यवहितोत्तरत्व संबंधस्य वक्तुम् अशक्यत्वाच्च। अतः प्रथमं समाधानं न युज्यते। द्वितीये शब्दज शब्दन्यायेन पदप्रत्यक्ष उपपादने अपि पदस्य प्रत्यक्षत्वम् उपपादयितुं शक्यम्। अर्थात् चरमवर्ण प्रत्यक्ष पर्यन्तं पूर्वपूर्ववर्णाः पूर्वपूर्ववर्णैः जायमानाः वर्णाः भवन्ति इत्यतः सम्पूर्णस्य पदस्य प्रत्यक्षत्वं शक्यम्। शब्दज शब्दन्यायेन पदप्रत्यक्ष उपपादने अपि पदस्य अविद्यमानत्वेन, तथापि अन्तिमवर्णः यदा उच्चार्यते तत् समनन्तरं संपूर्णं पदं नष्टमेव। पदस्य अविद्यमानत्वेन तत्र शक्त्याश्रयत्वस्य ग्रह अनुपपत्तेः। यदि पदं विद्यते तर्ह्येव अयं शक्त्याश्रयः इति वक्तुं शक्यः। अत्र पदस्य प्रत्यक्षत्वं साधितं, किन्तु पदस्य विद्यमानत्वं तु न साधितं। पदं तु नष्टमेव। पदस्य अविद्यमानत्वेन तत्र अविद्यमाने पदे शक्त्याश्रयत्वस्य ग्रह अनुपपत्तेः अयं शक्तेराश्रयः इति वक्तुं न शक्यते। अविद्यमाने आश्रयत्व अङ्गीकारे चिन्ता नास्ति, यद् न विद्यते तत्रापि आश्रयत्वम् अङ्गीकुर्मः इति यदि वदन्ति, नष्टो घटो जलवान् इत्याद्यापत्तेश्च। नष्टः घटः जलवान् इति प्रयोगः स्यात्। किमर्थं? यद्यपि यः घटः विद्यते तत्रैव स एव जलस्य आश्रयः भवितुम् अर्हति, अतः घटो जलवान् इति प्रयोगः भवति। अविद्यमानः घटः कथं वा जलस्य आश्रयः स्यात्? यदि अविद्यमाने पदे शक्तेः आश्रयत्वम् अङ्गीक्रियते तर्हि समानन्यायेन अविद्यमाने घटे जलाश्रयत्वम् अङ्गीकर्तव्यम्। तथा च नष्टो घटो जलवान् इति स्यात्, तत्तु न इष्यते, न केनापि इष्यते, यतोहि न कस्यापि अनुभवसिद्धं। तादृशः प्रयोगः न भवत्येव। अतः अविद्यमाने पदे शक्त्याश्रयत्वस्य अङ्गीकारः न शक्यते इति द्वितीयं समाधानम् अपि न युज्यते। तृतीयः समुक्तः पूर्वपूर्ववर्णस्य अनुभवेन जन्यः यः संस्कारः तत्सहितस्य अन्तिमवर्णस्य, चरमः नाम अन्तिमवर्णस्य अनुभवेन शाब्दबोधः भवति इत्युक्तं। तृतीये येन क्रमेण अनुभवः तेनैव क्रमेण तत् संस्कारस्थितिः इत्यत्र विनिगमका भावात्। अनुभवे क्रमः भवति, सो केनचित् क्रमेण अनुभूयते, किन्तु संस्कारः क्रमरहितः। So when it enters the mind, the samskara in the mind is not in the order.
right? So if we want to remember what happened in our childhood, do we go through everything that happened in between, in the intervening time? So something, the samskara of childhood, it can be recollect directly now without having to go through all the intervening samskaras, right? So samskare kramah nasti. यः कोऽपि संस्कारः यस्मिन्नपि काले पुनः उद्बुद्धः भवितुमर्हति. संस्कारे क्रमः नास्ति, अनुभवे एव क्रमः. So it is only the anubhava which has an order. You experience things in a particular order, but you do not recollect them in the same order. You can recollect anything at any time. Samskare kramah nasti. Samskarasya kramarahityam sarvanubhava siddham. Tatha sati yena kramena anubhavah तेनैव क्रमेण तत्संस्कारस्थितिः इत्यत्र विनिगमका भावात् सरो रसः नदीदीनः इत्यादौ विपरीत संस्कार उद्बोधेन. सरः इति एकं पदमस्ति. तत्र कथं भवति? इदानीं तृतीयः पक्षः यदि अङ्गीक्रियते तर्हि सकार अकार रेफ अकाराणां संस्कारेण सहितस्य विसर्गस्य अनुभवेन शाब्दबोधः, सरशब्दस्य शाब्दबोधः. रसः इत्यस्ति, तत्र कथं शाब्दबोधः? ते एव वर्णाः, ये सकार अकार रेफ अकार विसर्गाः, ते एव रेफ अकार सकार अकार विसर्गाः अत्रापि सन्ति. अतः अनुभवे क्रमः भवति, किन्तु यदा संस्कारः क्रियते तस्यैव सकारस्य अकारस्य रेफस्य च संस्कारेण सहितः अन्तिमः विसर्गः. तर्हि सरः इति उच्चारिते रसशब्दार्थस्य प्रतीतिः स्यात् इति आपत्तिः. Understood? Because samskara does not have an order, what you have is just a set of samskaras. Say if there are 3 letters, say you have sakara, akara and repha, or even considering the other akara as bhinna, you have sakara, 2 akaras and repha, the samskara of sakara, repha and 2 akaras. So even in rasaha you have the samskara of sakara, repha and 2 akaras. Since samskara is not ordered, in both cases when you hear the final visarga, it is that visarga is accompanied by a similar samskara, which means that the meanings could be interchanged. So how do we say that saraha will give this particular meaning? Saraha ityasya asmin arthe shaktihi, rasaha ityasya अन्यस्मिन् अर्थे शक्तिः इति कथम्? उभयत्र संस्कारः समानः, तस्य क्षणस्य अनुभवोऽपि समानः किल इति. तृतीये येन क्रमेण अनुभवः तेनैव क्रमेण तत्संस्कारस्थितिः इत्यत्र विनिगमका भावात् सरो रसः नदीदीनः. अत्रापि तथैव नकारः अकारः दकारः ईकारः, एवं दकारः ईकारः नकारः अकारः इत्येवं समानवर्णाः यत्र सन्ति इत्यादौ विपरीत संस्कार उद्बोधेन. येन क्रमेण इष्यते तद् विपरीततया अपि संस्कारोद्बोधेन प्रत्येकम् अन्यार्थ प्रत्ययापत्तेः. सरशब्दे उच्चारिते रसपदार्थस्य प्रतीतिः स्यात्, नदी इत्युच्चारिते दीन इत्यस्य अर्थस्य प्रतीतिः स्यात् इति अन्यार्थ प्रत्ययापत्तेः. अतः तृतीयमपि समाधानम् अङ्गीकर्तुं न शक्यते. अन्यच्च वदति उत्पत्ति विनाशवद् वर्ण समुदाय रूप पदस्य. इदं पदम् अस्ति. पदं किं? वर्ण समुदाय रूपं पदं. वर्ण समुदायः कीदृशः? उत्पत्ति विनाशवत्. अर्थात् तार्किकानां मते, न तु अस्मन् मते. तार्किकानां मते वर्णाः उत्पत्ति विनाशवन्तः, अनित्याः वर्णाः उत्पद्यन्ते विनश्यन्ति. तादृश वर्ण समुदायः पदं. तस्य मनुष्यादिवद् भेदे. अर्थात् यत् पदम् इदानीं मया घटः इति पदम् उच्चारिते नश्यति. पुनः अन्येन केनचित् घटः इति उच्चार्यते, सोऽपि नश्यति. तर्हि उभयं समानं वा भिन्नं वा इति चेत् भिन्नम् इत्येव वक्तव्यं. मनुष्यादिवद् भेदे. वयं मनुष्याः उत्पद्यन्ते नश्यन्ति. एकः मनुष्यः अपरस्मान् मनुष्यान् भिन्नः इति तु अङ्गीक्रियते. अतः उत्पत्ति विनाशवद् वर्ण समुदाय रूप पदस्य मनुष्यादिवद् भेदे भाष्य विरोधापत्तेः. भाष्येण विरोधः. किं भाष्यम्? एकः इन्द्रशब्दः क्रतुशते प्रादुर्भूतः युगपत् सर्वयागे श्वङ्गं भवति इति भाष्य विरोधापत्तेः.
कदाचित् भाष्यकारेण एवम् उच्यते बहुषु क्रतुषु इन्द्रशब्दः प्रादुर्भूतः इन्द्राय स्वाहा इत्येवं क्रमेण एकः इन्द्रशब्दः क्रतुशते प्रादुर्भूतः प्रादुर्भूतः नाम अभिव्यक्तः सर्वत्र यदा ते इन्द्रशब्दम् उच्चारयन्ति तदा युगपत् समानकाले सर्वयागेषु अङ्गं भवति सर्वेषु यागेषु तदङ्गं भवति इति भाष्यकारेण उच्यते एकः इन्द्रशब्दः इति यदि क्रतुशते इन्द्रशब्दः उच्चार्यते नश्यति च तर्हि तस्य एकत्वं कथं शतम् एव इन्द्रशब्दाः किल तस्मिन् यज्ञे यः इन्द्रशब्दः उच्चारितः सः तस्मिन् यज्ञे अङ्गं भवति स एकः इन्द्रशब्दः इति कथम् इति प्रश्नः इति भाष्यविरोधः पत्तेः एवञ्च यदि वर्णानाम् उत्पत्तिविनाशवत्वं नाम अनित्यत्वम् अङ्गीक्रियते तर्हि भाष्यविरोधः भवति प्रादुर्भूतः इति यद्यपि भाष्यकारेण उपयुक्तं प्रादुर्भूतः इति पदं जातः इत्यर्थे उत्पन्नः इति किन्तु सः अर्थः न इति प्रतिपादयितुमेव प्रादुर्भूतः नाम अभिव्यक्तः इति अस्तु तर्हि तार्किकमतं निराकृतं तैः उक्ता वर्णः पदं वर्णः वाचकः इति मतमपि निराकृतं वर्णसङ्घातः वाचकम् इत्यपि निराकृतं ननु कस्तर्हि वृत्त्याश्रय शब्दः अस्तु भोः तर्हि भवतां मतेन शब्दः कः तस्य स्वरूपं कीदृशम् इति चेत् सः स्फोटात्मकः इति गृहाण स्फोटः एव शब्दः स एव वाचकः ननु कोऽयं स्फोटः अस्तु स्फोटः नाम कः उच्यते चतुर्विधा हि वागस्ति परा पश्यन्ति मध्यमा वैखरी च वाक् चतुर्विधा भवति परा पश्यन्ति मध्यमा वैखरी तत्र मूलाधारस्थ पवन संस्कारीभूता मूलाधारस्थ शब्दब्रह्मरूपा स्पन्दशून्या बिन्दुरूपिणी परा वागुच्यते अत्र प्रत्येकं चतसृणामपि वाचां स्वरूपं निर्वर्णयति नागेशः परावाक् कीदृशी मूलाधारस्थ पवन संस्कारी भूता मूलाधारचक्रे षट् चक्राणि सन्ति देहे तत्र मूलाधारचक्रे यः पवनः वायुः तेन संस्कृता मूलाधारस्थ मूलाधारचक्रे एव स्थिता शब्दब्रह्मरूपा शब्दब्रह्म परतत्वं यदस्ति तत्स्वरूपिणी स्पन्दशून्या स्पन्दः नाम मूवमेंट तद्रहिता बिन्दुरूपिणी बिन्दुरूपेण स्थिता अत्यन्तं सूक्ष्मा इत्यर्थः परा वाग् उच्यते सो सैव परावाक् अत्र अधः उच्यते षण्णवत्यङ्गुलो देहायामः तत्र 48तममधस्ताद् उपरि च परित्यज्य मध्ये मूलाधारः सो मूलाधार चक्र is the chakra at the base so where does it exist मध्ये देहमध्ये इत्युच्यते देहमध्यं प्रचक्षते षण्णवत्यङ्गुलः देहायामः the extent of the deha is considered to be षण्णवति angula so 96 angulas तत्र 48तमम् अधस्ताद् उपरि च परित्यज्य so leaving 48 angulas below and 48 angulas above so in that midpoint is the Mooladhara chakra okay so there are 6 chakras which are famous in the the tantra shastra and all that so tatra Mooladhara chakre Mooladhara sthita shabda brahma swarupa spanda shunya bindu rupini para vag uchyate नाभिपर्यन्तम् आगच्छता तेन वायुना यः पवनः आदौ मूलाधारचक्रे उद्भवति ततः उपरि नाभिपर्यन्तम् आगच्छता तेन नाभिं प्रति आगतेन तेन पवनेन अभिव्यक्ता मनोगोचरीभूता पश्यन्ती वागुच्यते so paravak is beyond perception it is the complete brahma swarupa okay bindu rupini ततः उपरि यदा वायुः आगच्छति नाभिस्थले मनोगोचरी भूता पश्यन्ती वाक् उच्यते so there we have the second kind of vak which is called pashyanti which can be perceived only through the mind
So not through the external ear, not through the buddhi, only through the manas. Etadvayam vak brahmayoginam samadhau nirvikalpaka savikalpaka jnana vishayah ityuchyate. So you can either say vak brahma yoginam or so shabda brahma yoginam. So those yogis who are established in the Brahma, which is the Shabda Swarupam Parabrahma. Tannishtanam yoginam samadhau. So samadhi sthitau. Samadhi is the final stage of perception when the Atman becomes one with the Brahma. Okay, so tasmin sthitau samadhau nirvikalpaka savikalpaka jnana vishayah. So samadhi is again of different kinds. So the details are in the Yoga Shastra. So jnana is also of two kinds. The jnana which you have during samadhi, nirvikalpaka and savikalpaka. So these are again terms of tarka. So they say jnana, nirvikalpaka jnana, which is just the knowledge of something devoid of any kind of attributes. Okay, you see something and you just perceive it as something. Okay, the existence of something without any attributes is called nirvikalpaka jnana, whereas savikalpaka jnana is with some attributes. So you identify it, say it is a, whether it is a man or whether it is a tree, sthanurva purushova ityadi. So any kind of identification of any attribute at all is called savikalpaka. So all jnana that we have is actually savikalpaka. Okay, so nirvikalpaka jnana is in the samadhi, where devoid of any other attributes you get the knowledge of Brahman. Okay, so etadvayam nama para and pashyanti. Para vak nirvikalpaka jnana vishayah. So when you reach the highest form of samadhi, in the nirvikalpaka jnana, the vishaya is the paravak, which is as good as the Shabda Brahma or the Parabrahma. Whereas a bit lower samadhi is called the savikalpaka samadhi, where you have the knowledge of something with the attributes, and in that case you can experience the pashyanti vak. Etadvayam vak brahma yoginam samadhau nirvikalpaka savikalpaka jnana vishayah ityuchyate. So that is para, the lowest or the most sukshma, and then you have the pashyanti. Next is the madhyama. Tataha hridaya paryantam agacchata tena vayuna. So when the air moves upwards towards the hridaya, so initially starting from the mooladhara, then in the nabhi, and then moving to the hridaya. Tataha hridaya paryantam agacchata tena vayuna abhivyakta tattadarthavachaka sphota rupa. So here we have the sphota. So this, the third vak, which is the madhyama vak, it is the actually the sphota. It denotes sphota. Tattadarthavachaka sphota rupa shrotra grahana ayogyatvena sukshma. And this vak is also sukshma, that is shrotra grahana ayogya. You cannot perceive it through the ears. It is not the external sound, it is an internal vak. Okay, so vak is not always that we hear. Okay, so we are not talking about the speech or the external sounds at all. So these are the internal vak. Okay, so probably there is no way to translate it exactly to English. So tataha hridaya paryantam agacchata tena vayuna abhivyakta tattad arthavachaka sphota rupa. So that is in the form of sphota, which actually conveys the meaning. So arthavachakaha sphotaha shrotra grahana ayogyatvena sukshma. And this is also sukshma in the sense that it cannot be perceived by the external ears. Tarhi katham jnayate japadau buddhi nirgrahya. So this is possible even for others, that is not yogis who have to go into the samadhi. So japadau, in case of japa etc., buddhi nirgrahya, buddhya grihyate natu shrotrena. So this sphota can be experienced not through the ears but through the intellect. Buddhi nirgrahya madhyama vaguchyate. Tataha, then having crossed all the three stages, asya paryantam agacchata tena vayuna. So when the vayu,
The air comes to till the mouth. Asya paryantam agacchata tena vayuna urdhvamakramata cha. And it still continues moving upwards. Murdhanam ahatya paravritya. So it hits the skull and then comes back. Murdhanam ahatya paravritya. Sorry. Yeah. Paravritya cha tat sthaneshu abhivyakta. So it hits the skull, comes back, and then those varnas are expressed through the particular sthanas. The sthana here refers to the utpatti sthana of the letters, which is the kantha, the murdha, the talu, etc. So that is how we say that the varnotpatti happens. That is the air which is rising up. It hits the skull and then comes back, and then through those that particular places, those letters are expressed. Okay. Ataha. So going back, tataha asya paryantam agacchata tena vayuna urdhvam utkramata cha murdhanam ahatya paravritya cha tattat sthaneshvabhivyakta parashrotrena api grahya vaikhariva guchyate. Now this is what we normally refer to as speech or words, but this is the most sthula form of the vak, the vaikhari, parashrotrena api grahya. So when it is expressed through those particular sthanas, then it becomes perceptible through the other ears. Okay, one's own ears or the other's ears. So this is the only vak which is shrotra grahya. The normal sounds that we hear is the vaikhari vak. But that is not the only kind of vak, and that might be anitya. Those sounds are expressed and then they are, not there and all that. But the actual vak lies within. Okay. So tadaha para vang mula chakrastha pashyanti nabhisamsthita hridistha madhyamagneya vaikhari kanthadeshaga iti vaikharya hi kritonadaha parashramana gocharaha madhyamaya kritonadaha spota vyanjaka uchyate. So these two are from the Vakyapadiya. So paravak mula chakrastha, muladhara chakre paranamni vak vidyate. Pashyanti nabhisamsthita. So the second kind, pashyanti, is situated in the nabhi. Hridistha madhyama gneya. The madhyama vak is in the hridaya. Vaikhari kanthadeshaga. And coming out from the kantha, the actual sounds that we hear are all vaikhari. Vaikharya hi krito nadaha parashramana gocharaha. So the nada or the sounds which we generate from the vaikhari are heard by the others, but the actual carrier of meaning, the actual thing which expresses meaning is not vaikhari. It is the previous stage, which is the madhyama. Madhyamaya krito nadaha spota vyanjaka uchyate. So it is the madhyama sound which expresses spota, that is a meaningful word, shabda, and not vaikhari. Iti cha uchyate. Okay, so we have the four kinds of words, of which para and pashyanti can be perceived only by yogins during their samadhi. The madhyama vak is the one which expresses phota, that is not perceptible through the ears. It is sukshma and can be known through the intellect, buddhi nirgrahya during japa, etc. The ultimate sounds that we hear are the vaikhari vak, but it is not the vaikhari which actually expresses the meaning, but madhyama. Okay. So paravang mula chakrastha pashyanti nabhisamsthita hridistha madhyamagneya vaikhari kanthadeshaga vaikharya hi kritonadaha parashramana gocharaha madhyamaya kritonadaha spotavyanjaka uchyate. Yugapadeva madhyama vaikharibhyam nadaha utpadyate. So there is no time delay. You have madhyama and then you have vaikhari coming out together.
Tatra madhyamanadaha arthavachaka sphotatmaka shabdavyanjakaha. So the madhyamanada expresses the sphota, which in turn expresses the meaning. So madhyamanadaha arthavachakasya sphotatmakasya shabdasya vyanjakaha. Now sphota is not heard. Okay, that is why it is not vachya. It is a vyangyartha, that is which is implied, okay, by the madhyamanada, and it is this sphota which is arthavachaka, which expresses the meaning. Vaikhari nado dhvanihi. So the sound of the Vaikhari nada is also called dhvanihi, which is a sound. Sakala jana shrotramatra grahyaha, and it can be perceived only through the shrotrendriya, but of everybody. It can be heard through everybody's ears. Bheryari nadavat nirarthakaha. But the Vaikhari nada does not have any meaning. It is just a sound. Bheryadi nadavat. When you hit a bheri, that is a drum or any instrument, you get the sound, but that sound does not carry any meaning. Similarly, the externally perceptible sound does not have any meaning. Vaikhari nadaha dhvanihi sakala jana shrotramatra grahyaha bheryadi nadavat nirarthakaha. Madhyama nadascha sukshmataraha. Whereas the madhyama is sukshma. Okay, it is not as perceptible like the Vaikhari. Karanapidhane japadaucha sukshmatara vayu vyangyaha. So it is produced through a very subtle vayu. Karanapidhane japadaucha shabda brahma rupa sphota vyanjakascha, and it expresses the sphota, which is nothing but the shabda brahma. Tadrisha madhyamanada vyangyaha shabdaha sphotatmakaha brahmarupaha nityascha. And this sphota is what? Madhyamanada vyangyaha shabdaha. So it is a shabda which is expressed through the madhyamanada. It is brahmarupa and it is nitya. Okay, so shabdaha nityaha ityukte किम अस्माभिः श्रूयमाणाः अथवा उच्चार्यमाणः शब्दः नित्यः इत्यर्थः न, ब्रह्मस्वरूपः स्फोटात्मकः शब्दः नित्यः इति वैयाकरणानां सिद्धान्तः। तदाह हरिः। अतएव भर्तृहरिः वाक्यपदीये वदति अनादिनिधनं ब्रह्म शब्दतत्त्वं विवर्तते अर्थभावेन प्रक्रिया जगतो यतः इति. So this is the first shloka of the Vakyapadiya. Okay, so the Vakyapadiya is the principal text which laid the foundations for development of Vyakarana as a philosophy. Okay, rather than just being the Vedanga or analyzing words, it is the Vakyapadiya which lays the complete foundation for everything, for Sphota and Shabda Brahma and all such philosophical aspects of Vyakarana. So even though the major practical aspects of Vyakarana come from the Mahabhashya, the philosophical aspects, they are found in the Bhashya. So as he quoted something from the Bhashya, then there are indications of it, but there is no explicit discussion of this in the Mahabhashya. So it is Bhartrhari who first, we don't know if there were texts before Bhartrhari which spoke of this. The earliest available text for us which speaks of Sphota, which defines Sphota and Shabda Brahma is the Vakyapadiya. Okay, and he makes that very clear right from the first shloka, because the first shloka itself he says is this: Anadi Nidhanam Brahma. Brahma nama Param Brahma. Anadi Nidhanam. Adihi Adyanta Rahitam ityarthaha. Adirapi nasti, Antyamapi nasti. Shabda Tattvam. And it is actually the Brahma is Shabda Tattva. The ultimate truth of Shabdas is that Brahma. Yat Aksharam. And that which does not get, does not change in any way. Vivartate Arthabhavena. Kintu Yataha Yasmat Shabda Tattvat Jagataha Prakriya Arthabhavena Vivartate. So the everything which happens in the world is a Vivarta. Arthabhavena, there is two forms, the Namarupe Jagat. One is the Shabda and the Artha. So he says it is the Shabda Brahma itself which is expressed as the Artha. Vivartate. So the Vivartavada is the standard thing of the Vedantins, right? So there are different kinds of Vadas among the philosophy. So there is the Utpatti Vada, that is Arambhavada, which means it was created.
or there is parinamavada, so it is a modification or a transformation. There is the vivartavada. What is vivartavada? Atatvikaha anyatha bhavaha vivartaha. Anyatha bhavaha, it is something which appears as something else, but that transformation is atatvika, not real. So something appearing as something else, but actually it is, there is no parivartana, there is no actual modification, that is vivarta. For example, you have say piece of gold, and then you see some finely made kundalas, so they appear different but they are actually the same. It is a anyatha bhavaha atatvikaha, whereas parinama is something which has actually changed. Say kshiram, milk becoming curds, okay, so that is parinama, it changes. So it is, there is a real change, but if the change is not real, atatvikaha anyatha bhavaha vivartaha. So that is the siddhanta of the Vedantins also. They say the Parabrahma, all beings, the whole world is derived from the Brahma through vivarta. That is, it is Brahma itself that we see. Even though we perceive it as something different, it is actually the same. Vivartavada. And we also, I mean, the Vaiyakaranas also accept the same Vivartavada. We say the Parabrahma is nothing but the Shabda Tattva. So that Shabda is modified into all Arthavada. I mean, there is Vivarta as Vivarta. Arthabhavena Vivartate. इत्यर्थः अनादिनिधनं ब्रह्म शब्दतत्त्वं यदक्षरं विवर्तते अर्थभावेन प्रक्रिया जगतो यतः ayameva sphotaha. So this Shabda Brahma is what we also call Sphota. Okay. So the question is, the Vakyapariya an independent text, or was it completely based on the Mahabhashyam? It was an independent text. It is not a commentary or anything. Many of his things are based on the Bhashya, of course, and it is not totally disconnected from the Bhashya. Everything that he says regarding the words themselves and you know, the different actual grammatical concepts such as the Vakya or the Karakas, the Nipatas, everything. I mean, the actual grammatical aspects are all derived from the Bhashya. He does not directly comment on it, but the Vakyapaniya is all Karikas. So he expresses them in the form of shlokas. So it is an independent text based on the Mahabhashya, but the part about this, especially the first thing, which is the Brahmakanda, and the part about Sphota, it seems to be a development at least. I mean, there might have been slight bijas in the Mahabhashya, but the development is definitely Bhartrhari's. Okay? I mean, it's a very good, I mean, it's a text which has huge contributions to furthering of Vyakarana, both as a philosophy and as a, you know, the grammar itself. Okay. One of the path-breaking works in Vyakarana is definitely Vakyapadiya. Okay, so we will stop here. There is some more to Sphota, but this is the idea. So what the thing is, we are talking at different levels basically. The Tarkikas, they are looking only at the hearable sounds. When they say varanaha nityaha utpadyante nashyanti or ucharita pratidvamsi, they are talking only about the sounds. Okay, the sounds which are heard. We are saying that that is not all that is to sound. Sound is much more vyapaka than that. So para pashyanti, madhyama, vaikhari, all these are nadas, in which the para pashyanti are only for the yogins in samadhi. It is the madhyama nada which is called sphota, and which is the actual artha bodhaka, and that is nitya. Okay, so that is not ucharita pradvamsi, it is nitya and therefore pratyaksha. It is also pratyaksha. All the objections that he mentioned earlier for the Tarkikas will be countered by this. Okay? And you say I am purvaha, I am paraha. So obviously when it is nitya, it is pratyaksha, you can have the purva, para, etc. And it is all other objections are answered by accepting the theory of Sphota. Okay, so he goes on explaining a bit more about Sphota, but we'll stop here for today. Any questions? Yes, Paul. Yeah. So the it seems like the essence of the discussion today would be that the
our actual speech is coming from Brahma, which is originating from the Muladhara chakra? Yes. Okay. Yeah, that is the understand. And it simultaneously comes through the vocal cords? Yeah, the Madhyama and Vaikhari, the Madhyama when it comes to the Hridaya, so there the expression of the Madhyama Nada and the expression of the Vaikhari Nada, which is the external speech, is simultaneous. Whereas Parapashyanti is not perceptible by us at all, so he doesn't talk about those. Okay. But that's perceptible by the yogis? Yeah, in Samadhi, at the final stages, not even during, I mean, it's not during the sadhana, it is only in Samadhi. In Nirvikalpa Samadhi, or near... Yeah, Para in Nirvikalpaka and Pashyanti in the Savikalpaka Samadhi. Yeah, Nirvikalpa. Okay. All right. Thank you. Yeah. Very good. Okay. So, Shabdasya Swarupam Kim iti Vishaye Asmabhe Vicharyate. So, Varnaha Pratyekam Vachakaha Nama Bahihi Shrutaha Varnaha Eva Shabdaha Te Eva Vachakaha. So, there is nothing other than what is actually heard. Iti Mate. वर्णाः प्रत्येकं वाचकाः इति चेत् द्वितीयादि वर्ण वैयर्थ्यापत्तिः प्रथमवर्णेनैव यदि अर्थबोधः भवति तर्हि द्वितीयवर्णस्य अपेक्षा एव नास्ति इति वर्णसङ्घातः वाचकः इति चेत् एकं तु उच्चरितप्रध्वंसित्वेन यौगपद्य असम्भवः एकः उत्पन्नः नष्टः द्वितीयः उत्पन्नः नष्टः इत्येवं चेत् वर्णस्य सङ्घातः एव न भवति समकालिकत्व अभावात् तथा च अप्रत्यक्षः क्षणस्थायित्वात् क्षणात्मकः कालः न प्रत्यक्षः किञ्च अयं पूर्वः अयं परः इत्यादि व्यवहारस्य अनुपपत्तिः इति भवति अनित्याः शब्दाः इति तार्किकमते ते त्रेधा समाधानं वदन्ति उत्तरोत्तरवर्णे पूर्वपूर्ववर्णवत्वम् अव्यवहित उत्तरत्वसम्बन्धेन गृह्यते इति एकं समाधानं किन्तु नष्टविद्यमानयोः अयं सम्बन्धः वक्तुम् अशक्यः यदि द्वयोः विद्यमानत्वमस्ति तर्हि अयं पूर्ववर्णः अयम् उत्तरवर्णः इत्यादि व्यवहारः किन्तु एकः नष्टः अपरः विद्यमानः सोऽपि नष्टः पुनः अपरः विद्यमानः इति चेत् सम्बन्धः वक्तुं न शक्यते इति नागेशस्य उत्तरम् शब्दजशब्दन्यायेन चरमवर्ण उच्चारणपर्यन्तं पूर्वपूर्ववर्णजाः शब्दाः भवन्ति तेन प्रत्यक्षत्वं सम्भवति इति चेत् प्रत्यक्षत्वसम्भवे अपि अविद्यमानस्य पदस्य आश्रयत्वं न सम्भवति यथा अविद्यमानस्य घटस्य जलाश्रयत्वं न युज्यते एवं अविद्यमानस्य पदस्य शक्त्याश्रयत्वं न युज्यते अस्मन्मते तु नित्यः सर्वदा भवति इत्यतः शक्त्याश्रयः स्फोटः इति युज्यते पूर्वपूर्ववर्ण अनुभवजन्य संस्कार सध्रीचीन चरमवर्णानुभवतः पूर्वपूर्ववर्णानाम् अनुभवेन कश्चित् संस्कारः जायते तेन सहितस्य अन्तिमवर्णस्य अनुभवात् शब्दबोधः भवति इति चेत् संस्कारस्य क्रमरहितत्वात् अक्रमे उद्बोधः भवति चेत् संस्कारस्य अन्यार्थप्रत्ययापत्तिः यत्र वर्णाः समानाः यथा नदी दीन इति अथवा सरः रसः इति तत्र अन्यार्थप्रत्ययस्य आपत्तिः अतः त्रीण्यपि समाधानानि न युज्यन्ते तर्हि किम् अस्मन्मते इति चेत् चतुर्विधा वाग् अस्ति परा पश्यन्ति मध्यमा वैखरी चेति तत्र परा वाक् मूलाधारचक्रे पश्यन्ति नाभ्यां भवति समाधौ ज्ञानविषयः शब्दब्रह्म वेदिनः ये योगिनः तेषां निर्विकल्पकसमाधेः ज्ञानविषयः भवति परावाक् सविकल्पकसमाधेः ज्ञानविषयः भवति पश्यन्ति वाक् मध्यमा हृदये स्थिता सूक्ष्मा अर्थात् श्रोत्र अप्रत्यक्ष it cannot be heard through the ears spota vyanjika and it is the madhyama which expresses the spota form of the shabda whereas vaikhari is the external sound parashravana gochara kintu nirarthaka it does not carry any meaning just like the sound of a bheri drums or anything so this external sound does not carry any meaning it just helps to
set flame to the madhyama. So he comes later if vaikhari does not have any meaning. So how do we understand something when you speak? We understand by hearing that external sound, right? So katham bhavati iti agre vakshyati. So shabdah sphotatmakah brahmarupah nityah. So the actual shabda, when we talk of shabda, it is nitya. It is the sphota that we are talking about, not the vaikhari dhvani, and it is Brahma Swarupa. So it is the Parabrahma, all the attributes of Brahma. So the Eka, Akhanda, Nirguna, etc. apply to Shabda Brahma also. Okay. So Ekaha Akhandascha. So etadapi agre pratipadyate. So katham tarhi shabda bheda pratitihi bhinnanam shabdanam pratitihi katham ityadi agrima varge pashyamah. शिवन्नत्वा हि नागेशे नानिन्द्या परमा लघुः वैयाकरणसिद्धान्तमञ्जूषैषा विरच्यते। धन्यवादः।